सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सिक्खानां गुरुः गोविन्दसिंहः महता विषादेन गृहम् आगतवान्, यतः तस्य 4 अपि पुत्राः मुघलैः सह प्रवृत्ते युद्धे वीरमरणं प्राप्तवन्तः आसन्। विषादेन गृहम् आगत्य उपविष्टवन्तं पतिम् अपृच्छत् पत्नी, आवयोः पुत्राः कुत्र? ते न आगताः किम्? इति। क्षणं विरम्य गोविन्दसिंहः अवदत्, प्रिये, आवयोः 4 अपि पुत्राः इतः परं न प्रत्यागमिष्यन्ति, यतः ते धर्मयुद्धे वीरगतिं प्राप्तवन्तः इति। एतां वार्तां श्रुत्वा पत्नी नितरां दुःखसन्तप्ता अभवत्। किं मम 4 अपि पुत्राः न सन्ति इदानीम्? इतः परं का वा गतिः मम? मम हृदयसन्तापः कथं वा उपशान्तः भवेत्? हा हन्त विधे, कीदृशी गतिः प्रदत्ता त्वया? धिक् तव निष्करुणताम् इति विलपन्ती उच्चैः रोदनम् अकरोत् सा। तस्याः कपोलस्य उपरि अश्रुनदी प्रावहत्। गोविन्दसिंहः गाम्भीर्येण अवदत्, किमर्थम् एवं रोदिति भवती? किं पुत्राणां वियोगः मां न बाधते? नितरां बाधते एव। तथापि कर्तव्यं स्मृत्वा सर्वं कष्टेन सहे। सर्वं भगवता दत्तं। वीरगतिं गताः पुत्राः किं विलपनेन प्रत्यायान्ति? न खलु इति। उपदेशः सरलः, किन्तु आचरणं कठिनं। मातुः मम हृदयस्य सन्तापः कथम् अवगम्येत पुरुषेण भवता इति सक्रोधम् अवदत् तस्य पत्नी। तदा गोविन्दसिंहः अवदत्, आवयोः पुत्राः अमृतपुत्रताङ्गताः। तद्विषये गर्वः भवतु। आवयोः अश्रूणि तेषां सद्गतिं न वारयेयुः। वस्तुतस्तु युद्धे ये मृताः ते सर्वे अपि अस्मत्पुत्राः एव खलु। पुत्रवियोगं प्राप्तवन्तः जन्मदातारः सान्त्वनीयाः अस्माभिः। प्रजाः एव अस्मत्पुत्राः इति चिन्तय। अस्य चिन्तनस्य अनुष्ठानात् भवति अपूर्वम् आनन्दम् अनुभवेत्। अस्मान् परितः विद्यमानं परिसरं मनः इच्छति चेत् वयं सन्तोषेण जीवेम, नो चेत् वयम् अशान्तिसागरे निमज्जेम। अत एव ज्ञानिनः वदन्ति, प्रपञ्चे निर्लिप्ताः सन्तः वयं जीवेम इति। उत्तिष्ठ, कर्तव्यपरायणा भव इति।